हृषीकेशं तदा वाक्यम् इदमाह महीपते। अर्जुन उवाच। सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत। हृषीकेशं तदा वाक्यं हृषीकेशं तदा वाक्यम् इदमाह महीपते इदमाह महीपते। अर्जुन उवाच। सेनयोरुभयोर्मध्ये सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत रथं स्थापय मेच्युत। हृषीकेशं तदा वाक्यम् इदमाह महीपते। अर्जुन उवाच। सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत।